ஸ்ரீ குரு பியூனமக அனைவருக்கும் நமஸ்காரம் நாம் ஸ்ரீ ஆதிசங்கரர் இயற்றிய வேதசாரமான ஸ்ரீ ராம புஜங்க ஸ்தோத்திரம் பாராயணம் செய்யலாம் ஸ்ரீ ராம புஜங்க பிரயாத்த ஸ்தோத்திரம் விஷுத்தம் பரம் சச்சிதானந்த ரூபம் குணாதாரமாதாரஹீனம் வரேன்யம் भान्तं गुहान्तं गुणान्तं सुकान्तं स्वयं दाम रामम् प्रपद्ये शिवं नित्यमेकं विभुं तारकाक्यं सुकाकारमाकार शून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महेशम् प्रपद्ये यदा वर्णयत्कर्णमूलेन्तकाले शिवो राम रामेति रामेति काश्याम् तदेकम् परम् तारकब्रह्मरूपम् भजेहम् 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 महारत्नपीठे शुभे कल्पमूले सुकासीनमादित्यकोटिप्रकाशम् सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेहं भजेहं क्वणरत्नमञ्जीरपादारविन्दं लसन्मे कलाचारुपीताम्बराढ्यम् महारत्

पुरः प्राञ्जलीनाञ्जनीयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तम् भजेहं भजेहं सदा रामचन्द्रं त्वदन्यं न मन्ये न मन्ये न मन्ये यदा मत्समीपम् कृतान्तस्समेत्य प्रचण्ड प्रकोपैर्भटैर्भिषयेन्मा तदा विष्करोषि त्वदीयं स्वरूपम् सदा पत्प्रणाशम् निजे मानसे मन्दिरे सन्निदेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकयीनन्दनेन कै स्वशक्त्यानुभक्त्या च संसेव्यमान स्वभक् ग्रगण्यैः कपिशैर्मखीशैः अनेकैरनेकैश्च राम प्रसीद नमस्ते नमोऽस्ति च राम प्रसीद प्रसादि प्रसादि प्रकाशं प्रभो मां दैवं परं मे यदेकं सुचैतन्यमे तत्त्वधन्यं न मन्ये यतो बोधमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरञ्च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलव्याय तुभ्यं नमो वेद वेद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्तप्रपञ्च प्रभोगप्रयोगप्रमाणप्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवं विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै शिलापि त्वदङ्ग्रिक्षमासङ्गिरेणुप्रसादादि चैतन्यमादत्त राम नरस्त्वत्पदद्वन्द्वसेवा विधानात् सुचैतन्यमेतीति किंचित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयं नरायै स्मरन्त्यन्वकं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तन्न पश्यन्त्यतो ते सपुण्यसगण्यशरण्यो ममायं नरो वेदयो चूडामणिं त्वाम् सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परन्दाम राम प्रचण्डप्रतापप्रभावाभिभूत प्रभूतारिवीरप्रभो रामचन्द्र बलं ते कथं वर्ण्यते यतो कण्डिचण्डीशको दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्तरक्षो गणेशं भवन्तं विना रामवीरो नरो वा सुरो वामरो वा सदा राम रामेति रामामृतम् ते सदा राममानन्द पिबन्तं नमन्तं सुदन्तं हसन्तं सुदन्तम् नितान्तम्

अलङ्केशकालैरसुग्रीवमित्रैः अरामाभिधेयैरलम् दैवतैर्नः अवीरासनस्तैरचिन्मुद्रिकाड्यैः अभक्ताञ्जनीयादितत्त्वप्रकाशैः अमन्दारमूलैरमन्दारमूलैः अरामाभिधेयैरलं दैवतैर्नः असिन्धुप्रकोपैरवन्द्यप्रतापैः अबन्धुप्रयाणैरमन्दस्मिताड्यैः अदण्डप्रवासैरकण्डप्रबोधैः अरामाभिधेयैरलं दैवतैर्नः हरे रामसीतापते रावणारि करारे मुरारे सुरारे परेति लपन्तं नयन्तं सदा कालमेवं समालोकयालोकया शेषबन्धो नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकयी नन्दनेड्य नमस्ते सदा वाणराधीश वन्द्य नमस्ते नमस्ते सदा रामचन्द्र प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डरिकाल प्रसीद प्रसीद प्रपन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र भुजङ्गप्रयातं परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यम् पठन् सन्ततं चिन्तयन् स्वान्तरङ्गे स एव स्वयं रामचन्द्रः सदन्यः स एव स्वयं रामचन्द्रसदन्यः स एव स्वयं रामचन्द्रसदन्यः इति श्रीमच्चङ्कराचार्यकृतं श्रीरामभुजङ्गप्रयातस्तोत्रं सम्पूर्णं श्रीगुरुभ्यो नमः हरिः ओ